श्रीगणेशलक्ष्मीस्तोत्रम्। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ हां हीं हूं हौं हौं हा हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ हां हीं हूं हौं हौं हा हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ हां हीं हूं हौं हौं हा हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम्। ॐ हां हीं हूं हौं हौं हा हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव।
चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम्
अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हूं हौं हौं हा हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हूं हौं हौं हा हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हूं हौं हौं हा हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हूं हौं हौं हा हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च
स्वयं लक्ष्मीर्नमच्युते। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां हीं हूं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युते। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां हीं हूं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युते। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां हीं हूं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युते। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां हीं हूं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव।
चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्य
योग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य
पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः।
सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हेरम्बाय नमो नमः सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने
लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हुं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय। सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक। इदं गणपतिं
पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हूं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हूं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हूं हौं हौं हा हिरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति। ॐ नमो विघ्नराजाय सर्वसख्यप्रदायिने दृष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नाग्ययोग्यपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् ॐ हां ह्रीं हूं हौं हौं हा हिरम्बाय नमो नमः। सर्व
सर्वसिद्धिप्रदोऽस्ति त्वं सिद्धिबुद्धिप्रदो भव चिन्तितार्थप्रदस्त्वं हि सततं हि मोदकप्रिय सिन्दूरारूढवस्त्रैश्च पूजितो वरदायक इदं गणपतिं स्तोत्रं य पठेत् भक्तिमानः नरः तस्य देहं च गेहं च स्वयं लक्ष्मीर्नमच्युति।